स्वाध्यायमदीयानो संप्रदिष्टापि सकल्पेव मध्ययन् यावदायुषं ब्रह्मलोकमपि संवर्तते न च पुनरावर्तते न च पुनरावर्तते ओम आप्यायन्तु ममाङ्गानि वाक्प्राणचक्षुश्रोत्रमदो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मामृतं माहं ब्रह्म निराकुर्यान् मामा ब्रह्म निराकरोति निराकरणं मे अस्तु तदात्मनिरते यौपुरुषधर्माः ते मयि सन्तु तमेकन्नारायणम् रूपवकारं ब्रह्मा चेतजनस्मशिरोजो धीयते प्राकरदीयानो रात्रिकृतं पापन्नाशयति सायं दीयानो दिवसकृतं पापन्नाशयति माध्यन्तिनमादित्यादिमुखोः दीयानः पञ्चपादमुपपादकाः प्रभज्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति एवं वेद कर्मज्ञ समय प्रमाणं वेदाश्वत्वारोपन्नां ब्राह्मणक्षत्रिय वैश्यशूद्रा येषां पूर्वपूर्वो जन्मदष्टेगात् ततस्तप्रतो वृद्धो ब्राह्मणैः सह यदि परमपुरुषाय मुक्तैश्वर्य तर्हि तस्य स्वतन्त्रवत्तेन तत्संकल्पान् मुक्तस्य पुनरावृत्तिम् असंशय असंख्येयत्राह अनावृत्तिशब्दात् यथा निखिलहेय प्रत्यनीक कल्याणैकतानः जगज्जन्मादिकारणं समस्त वस्तु विलक्षण सर्वज्ञ सत्य संकल्प आश्रित वात्सल्येक जलधिः परमकारुणिको निस्समस्त समाभ्यस्यते संभावनः परब्रह्माभिधानः परमपुरुषो अस्ति इति शब्दादवगम्यते एवमहरहर अनुष्ठानमान वर्णाश्रम धर्मानुगृहीत तदुपासन रूप समस्त वस्तु समाराधन प्रीतः उपासीना अनादिकाल प्रवृत्तानंद दुरस्त कर्म संचय रूपादि विद्यां विनिवर्त्य स्वायायात्म अनुभव रूपानुविधि अतिशयतायित क्षयानन्दं प्राप्य पुनरावृत्ति अतीत्य अपशब्दादि देवागम्यते शब्दश्च स कल्वेवं वर्तयन् यावदादुषं ब्रह्मलोकाम् अपि सम्पद्यते न च पुनरावर्तते इत्यादिकः तथा च भगवता स्वयमेव उक्तं मामे विपद्य पुनर्जन्म दुःखालय शमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मण्य भवनान् लोकाः पुनरावृत्तेनोऽर्जुन मामे उद्युक्तेय पुनर्जन्म न विद्यते इति न उच्च कर्म बन्ध संन्यास कुचि संकुचित ज्ञानस्य परब्रह्मानुभवैक स्वभावस्य तदेक प्रियस्थान वधिकाशितेक्ष्यानन्द ब्रह्मानुभवतो अनन्यपेक्षा तदर्था अभ्यसंभवात् पुनरावृत्ति शंका न च परम पुरुषस्य तत्संकल्पो तदर्थ प्रियं ज्ञानिनं तद्वा कदाचिदावर्तिष्यति य एवं आह प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदारा सर्व एव इते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनां वन्दे ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समात्मा सुदुर्लभः इति सूत्राभ्यासः शास्त्र परिसमाप्तिं ध्योयति इति सर्वं समञ्जतम् इति श्रीभाष्यम् रामानुजांग्री निर्विष्टं इति सार्वभौमवचसा मावृत्ति यौवनं निर्दूतेन पारतन्त्रेया लीला सुखं वासरः अन्यकृत्य सदां प्रसक्तिमसदां गर्भोऽपि निर्वापितः शिष्यायुष्यमहे रहस्यत्रयसारोऽयं वेङ्कटेशविपश्चितः शरण्यदम्पतिविदां सम्मतसमकृत्यः जयतेन्द्रादिसूतिः जयतिमुकुन्दस्य वादयुगली तदुवेदनास्तिवेदी मन्यन्तो जयन्ति भुवि सन्तः सन्तश्रीरङ्गपृथ्वीशरणत्राणशेखराः जय
जयन्ति भुवनत्राणपदमन्वितरे नमः दाता गाता गदाना गणितमिला कामिले वामिलीना क्षीणा काणालवाणी दुर्णादिगसौ सौरमन्दारमन्दे क्षामा कौमारिलोतो जगति गुरुमतं गौरवा दूरवान्तं काशङ्का शङ्करादे वदितिपदौ भद्रवेदीं सुरे